ग्रहेषु यथा यथा राशियस्तां स्थितेषु सत्सु एवं ग्रह गुण गण विशेषण विशिष्टायां विशिष्टोऽयं शुभ पुण्य तीर्थौ ओम अद्य कश्यप गोत्र उत्पन्नोहम पंच प्रौरोहम अहम अपना नाम नामाहम नामाहम मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त फलप्राप्ति कामन्याहं मम गृहे च शरीरे उत्पन्न रोग व्याधि बाधा शमनार्थे आयुः आरोग्यता ऐश्वर्य अभिवृद्ध्यर्थे आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध ताप शमनार्थे ओ प्राप्त लक्ष्मी प्राप्त्यर्थे प्राप्त लक्ष्मी चिरकाल संसिद्ध्यर्थे राजद्वारे न्यायालये सर्वत्र विजय यश।